देवाय च प्रतिश्वासुनाय श्रदाय च नमो ओम श्रदाय च नमो ज्येष्ठाय च कनिष्ठाय च पूर्वजाकराय च नमो दुन्दुभ्याय च अनन्याय च दुष्टवे च प्रमुषाय च धूताय च प्रहीताय च नमो विषय्यजीव प्रतिष्ठेषुदेदा च जनुने च ज्योत्याय च पद्याय च कार्त्याय च नेत्याय च सूर्याय च तरत्याय च नमो वैशन्ताय च कोप्याय च वट्याय च वर्प्याय च वर्प्याय च मेघ्याय च विद्युत्याय च इंद्रियाय च ताप्याय च वात्याय च रेश्म्याय च वातव्याय च वातपायाय च नमो सोमाय च रुद्राय च नमो ताम्राय च रुमाय च नमो सिंहाय च पशुपते च नमो उग्राय च भीमाय च अग्रेवदाय च धूलेवदाय च नमः हन्त्रे च गणेतवृक्षवर्गेश पुस्ताराय नमः शम्भवे च नमः योभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तेजाय च कुल्याय च भार्याय च वार्याय च उदर्याय च उदर्याय च भाग्याय च षष्ठाय च पैन्याय च तिगत्याय च प्रहव्याय च पैन्याय च तिगत्याय च प्रहव्याय च नमो हिरण्याय च प्रपद्याय च किंशिलाय च चैनाय च कुबेरकाय किंशिलाय च चैनाय च प्रपद्ये च पुरतये च घोष्ठाय च गृहाय च